नमस्कारः। अद्य भारतसर्वकारेण प्रायोजितायां ई-स्नातकोत्तरपाठशालायां भवतां समेषां छात्राणां मित्राणां च हृदयेन स्वागतं व्याहरामि। अयि भो मित्राणि छात्राश्च, अद्य यः खलु पाठः वर्तते स वर्तते 30तमः पाठः अहोरात्रव्यवस्था। एवञ्च यत् खलु पत्रं वर्तते तद्वर्तते षोडशं पत्रं ज्योतिषशास्त्रेतिहासः स्वशास्त्रीयनिबन्धश्च। अयि भो मित्राणि, यथा वयं जानीमः यत् सूर्यसिद्धान्तादिग्रन्थेषु नवविधमानानां प्रतिपादनं वर्तते। यथा ब्राह्मं दिव्यं तथा पैत्र्यं, प्राजापत्यं च गौरवं, सौरं च सावनं चान्द्रम्, आर्क्ष्यं मानानि वैनव। अर्थात ब्राह्ममानं, दिव्यमानं, पैत्रमानं, प्राजापत्यमानम् इत्यनेन प्रकारेण नाक्षत्रमानपर्यन्तं नवविधमानानि पठितानि सन्ति। तेषु नवविधमानेषु दिनरात्रि अपि व्यवस्था वर्तते। यथा ब्राह्ममानेपि ब्रह्मणः दिनं तु एककल्पात्मकं भवति, सर्वरी अपि तावती प्रमाणेन भवति। अनेनैव प्रकारेण सौरमानेपि सावनमानेपि भवति। ततः इदमेव मानं गृहीत्वा अस्य पाठस्य प्रतिपादनं भविष्यति। पाठस्य अध्ययनात् पूर्वं यथा वयं जानीमः यत् कस्यापि पाठस्य कानिचित् उद्देश्यानि भवन्ति। यथा प्रयोजनं विहाय वा उद्देश्यं विहाय न कोऽपि जनः वा छात्रः कस्मिन्नपि कार्ये उद्यतो भविष्यति। तर्हि वयं सुबुद्धाः गणकाः कथम् उद्देश्यं विना वा उद्देश्यं विहाय पाठेऽस्मिन् प्रवृत्तो भविष्यामः। अतः पाठस्य अध्ययनात् पूर्वं पाठस्यास्य कानि च उद्देश्यानि सन्ति, पाठस्यावगमनेन किं भविष्यति, को वा लाभः भविष्यति इत्यस्य प्रतिपादनं प्रसङ्गानुगुण्येन अत्र मया क्रियते। प्रथमं तावत् यत् खलु प्रथमम् उद्देश्यं वर्तते तद्वर्तते ज्योतिषशास्त्रीयम् अहोरात्रव्यवस्था विषयकं तत्त्वज्ञानं भविष्यति पाठस्य अध्ययनेन। अर्थात केन प्रकारेण ब्रह्मणः अहोरात्रं भवति वा सावनमाने केन प्रकारेण वा कीदृशी वर्तते स्थिति अहोरात्र इत्यस्य। तदनन्तरं यत् खलु अपरम् उद्देश्यं वर्तते तद्वर्तते अहोरात्रव्यवस्था विषये दक्षता आगमिष्यति। अर्थात ध्रुवप्रदेशेपि षड्मासात्मकं दिनं भवति, एवं च षड्मासात्मिका रात्रिश्च भवति इति कथम् उत्पद्यते इत्यस्यापि निर्धारणं पाठस्यास्य अध्ययनेन सारल्येन भविष्यति। तदनन्तरं यत् खलु अपरम् उद्देश्यं वर्तते कालमानस्य अहोरात्रव्यवस्थावगमने सारल्यं भविष्यति। तदनन्तरं ज्योतिषशास्त्रे अहोरात्रव्यवस्थायाः भूमिकायाः ज्ञानं भविष्यति। अर्थात फलानां निर्धारणे यथा वयं जानीमः यत् सूर्यग्रहणं तु दिने एव भवति, चन्द्रग्रहणं तु रात्रौ भवति इति कथम् अत्र अहोरात्रयोः व्यवस्थायाः महती भूमिका वर्तते। अतः यः खलु पाठः पठिष्यति स तु अहोरात्रव्यवस्थायाः भूमिकायाः ज्ञाने कुशलः भविष्यति वा तस्य प्रतिपादने समर्थो भविष्यति। तदनन्तरं यत् खलु अपरम् उद्देश्यं वर्तते अहोरात्रव्यवस्था कीदृशा अस्ति एतस्याः सम्यक् बोधः भविष्यति। तदनन्तरं यत् खलु अपरम् उद्देश्यं वर्तते ज्योतिषशास्त्रे अहोरात्रव्यवस्था विषयक निबन्धादिलेखनस्य पटुतायाः विकासः भविष्यति। अर्थात अहोरात्र सम्बन्धी ये लेखाः सन्ति तेषां निर्धारणं कथं भवेत् इत्यस्यापि निर्धारणे दक्षः भविष्यति। अयि भो मित्राणि, यथा वयं जानीमः यत् वेदचक्षु ज्योतिषशास्त्रस्य विषयविस्तारं दृष्ट्वा विशिष्टकार्ये उपयोगार्थं त्रिस्कन्धेषु विभाजनं कालेऽस्मिन् अभवन्। तस्माद् एव कारणात् तत्र ज्योतिषशास्त्रं स्कन्धत्रयात्मकम् इति ख्यातं वर्तते। केचन ज्योतिषज्ञाः सम्प्रति ज्योतिषशास्त्रस्य 5 स्कन्धाः मन्यन्ते। तेषाम् अनुसारेण प्रश्नस्कन्धः, शकुनस्कन्धः एतौ 2 स्कन्धौ सिद्धान्त, संहिता, होरा इत्याख्यात स्कन्धत्रयातिरिक्तः वर्तते। ततः कालक्रमेण ज्योतिषशास्त्रस्य
तत्र अतिविस्तारात् ताजिक सामुद्रिक वास्तु स्वरभेदेन 9 स्कन्धाः अभवन्। वस्तुतः यथा वयं जानीमः यत् सम्प्रति अस्य ज्योतिषशास्त्रस्य अन्यापि बह्व्यः शाखाः प्रशाखाः अंक स्वप्न फेंगशुई टैरो कार्ड प्रभृतयः उद्भूताः दृश्यन्ते, परञ्च मुख्यत्वेन स्कन्धत्रयात्मकं ज्योतिषशास्त्रम् इति तु विदितं वर्तते। तत्र प्रथमं यत् खलु स्कन्धं वर्तते तद् वर्तते सिद्धान्तस्कन्धः। सिद्धान्तस्कन्धस्य किं लक्षणं वर्तते इत्यस्य विषये वक्ष्यते आचार्य भास्करेण। अर्थात् त्रुट्यादि प्रलयान्तकालकलना मानप्रभेदः क्रमान् चारश्च द्विषदां दिहा च गणितं प्रश्नस्तथा सोत्तरः भूधिष्ण्यग्रह संस्थितेश्च कथनं यन्त्रादि यत्रोच्यते सिद्धान्तः स उदाहृतोऽत्र गणितस्कन्ध प्रबन्धे बुधैः। अर्थात् यस्मिन् स्कन्धे त्रुट्याद्यारभ्य प्रलयान्तकालस्य गणना क्रियते, तथा च यस्मिन् स्कन्धे तत्र सोत्तरान् प्रश्नानां प्रतिपादनं वर्तते, तस्य स्कन्धस्य वा यस्मिन् स्कन्धे यन्त्रादीनां वर्णनं वर्तते, अर्थात् कस्य यन्त्रस्य किं लक्षणं वर्तते, केन प्रकारेण तस्य निर्माणं कर्तव्यम्, एतेषां विषयाणां वर्णनं यस्मिन् स्कन्धे वर्तते स वर्तते सिद्धान्तस्कन्धः। तदनन्तरं अपरः स्कन्धः वर्तते होरास्कन्धः। होरास्कन्धस्य विषये यदा विचार्यते तदा इत्यस्य विषये इत्यस्य किं प्रयोजनं वर्तते अस्मिन् सम्बन्धे उच्यते आचार्य वाराहमिहिरेण। यथा यदुपचितमन्य जन्मनि शुभाशुभं तस्य कर्मणः पंक्तिं व्यञ्जयति शास्त्रमेतत् तमसि द्रव्याणि दीपैव। अर्थात इदं शास्त्रं पूर्वजन्मार्जित फलानां प्रकटीकरणं यथा करोति तथा करोति यथा दीपः तत्तु अंधस्थपदार्थानां रहस्योद्घाटनं करोति इत्यर्थः। तदनन्तरं यत् खलु अपरं यः खलु अपरः स्कन्धः वर्तते स वर्तते संहितास्कन्धः। वस्तुतः संहितास्कन्धे समस्त ब्रह्मांडस्य विचारः दृश्यते वा समस्त भुवनस्य विचारः दृश्यते। अर्थात् उल्कापातस्य किं फलं भवति, निर्घातस्य किं फलं भवति, भूकंप इत्यस्य किं लक्षणं वर्तते, केन प्रकारेण अयं भूकंपः भवति एव। अनेन प्रकारेण बहुविध विषयाणां चर्चा संहितास्कन्धे क्रियते। तत्र संहितास्कन्धे वास्तुशास्त्रोऽपि वर्तते। संहितास्कन्धे एव एतेषां समेषां मुहूर्तादि विषयाणां निर्धारणं संहितास्कन्धे एव भवति। अत्र लिखितमपि नारद संहितायां श्लोकमिदं द्रष्टव्यं यत् सिद्धांत संहिता होरा रूपम स्कन्धत्रयात्मकं वेदस्य निर्मलं चक्षुः ज्योतिः शास्त्रम कलमसम्। अर्थात चेत् शब्दानाम् अर्थः क्रियते तदा किं भवति स्वरूपम्। सिद्धांत संहिता होरा रूपम अर्थात सिद्धांत स्कंधेन संहिता स्कंधेन होरा स्कंधेन इत्येवं रूपेण स्कंधत्रयात्मकम् अर्थात सिद्धांत संहिता होरा त्रिस्कंधयुतं वेदस्य अर्थात भगवतः वेदस्य निर्मलम् इत्युक्ते पवित्रं, चक्षुः इत्युक्ते नेत्रं, ज्योतिः शास्त्रम कल्मषम् अर्थात दोषरहितं ज्योतिषशास्त्रं वर्तते। वस्तुतः ज्योतिषशास्त्रं तु वेदपुरुषस्य नेतृत्वेन तिष्ठति। यथा भास्कराचार्येणापि उक्तं यत् कीदृशं स्वरूपं वर्तते तत्र उक्तं वर्तते यत् आचार्य भास्करेण यथा ज्योतिषशास्त्रस्तु चक्षुषत्वेन तिष्ठति वेदांगेषु। अस्य प्रतिपादनम् आचार्येण एकस्मिन् श्लोके कृतं वर्तते। यथा शिखा मयूराणां नागानां मणयो यथा तद्वद् वेदांगशास्त्राणां ज्योतिषं मूर्धनि तिष्ठति। अर्थात यथा मयूरेषु शिखा इत्यस्य स्थानं वर्तते तत्र नागानां मणयो यथा स्थानं वर्तते तेनैव प्रकारेण वेदांगेषु ज्योतिषशास्त्रस्य स्थितिः वर्तते। अत्र व्याख्यारूपेण चेत् वयं पश्यामः यत् भगवतः वेदस्य पवित्र नेत्रस्वरूपं समस्तदोषरहितं ज्योतिषशास्त्रं सिद्धांत संहिता होरा इति रूपेण त्रिस्कंधात्मकं वर्तते।
त्रिस्कन्धेषु मध्ये होरास्कन्धस्य नामकरणम् अहोरात्र शब्देन एव प्रतीयते, यतो हि होरा शब्दस्य व्युत्पत्त्या अस्पष्टं भवति। पश्यन्तु तावत् ज्योतिषशास्त्रस्य यस्मिन् स्कन्धे नक्षत्रेषु राशिषु ग्रहाणां वा स्थितिवशात् मनुष्यस्य सुख दुःखादीनं ज्ञानं भवति, स स्कन्धः होरास्कन्धः भवति। अहोरात्र शब्दः अहन च रात्रिश्च इत्यस्य समानरूपोऽस्ति। अहोरात्र शब्दे अ हो रात्र आदि अंत्यवर्णलोपात् आदि अंत्यवर्णलोपात् होरा शब्द अवशिष्यते। यथा आचार्य वाराहमिहिरानुसारेण होरायाः व्याख्या क्रियते। तत्र होरा शब्दस्य विषये किं वर्णितमस्ति आचार्य वाराहमिहिरेण। पश्यन्तु तावत् होरेत्यहोरात्र विकल्पमेके वाञ्छन्ति पूर्वा परवर्णलोपात्, अर्थात् अहोरात्र शब्द निष्पन्नः होरा शब्दोपि दिनरात्रि भागस्य खण्डमानं भवति। एकस्मिन् अहोरात्रे 24 होराः भवन्ति। एक अहोरात्र इत्युक्ते 24 होरा। वर्तमानकाले आङ्ग्लभाषायां प्रचलित हावर इति शब्दः होरा शब्दस्य एव विकृतरूपः प्रतीयते। सत्यमिदं वर्तते, एकस्मिन् अहोरात्रे राशिचक्रस्थाः 12 राशयः एकं समग्रं भगडं पूरयन्ति। अतः यद्येकस्मिन् अहोरात्रे 24 होरायां 12 राशयः भवन्ति, तदा एकस्मिन् होरायां किमिति? तदा 1 विभाजित 2 अर्थात् अर्धराशयः इत्युक्ते 1 होराकालः इति तु समायाति। अतः रास्यर्धभोगकालः होरा इति कथ्यते। तदा एकस्मिन् राशौ होराद्वयं भवति इति तु फलितेपि वर्णितं वर्तते। अनेन प्रकारेण होरा शब्दस्य निष्पत्तिवशात् अहोरात्र मूल शब्दस्य विस्तृतं ज्ञानम् अपेक्षते पाठेऽस्मिन्। अतः अहोरात्र विषये अस्मिन् पाठे वयम् अध्ययनं करिष्यामः। वस्तुतः ब्रह्माण्डान्तर्गतानां समेषां चराचराणां देवासुराणां च दिनरात्रिप्रमाणं व्यवस्था च पृथक् पृथक् भवति। मरीचिकारेण प्रोक्तं सूर्यसिद्धान्ते अर्थात् प्रदेशस्थद्रष्टुः सूर्योदय दर्शनान्तराल कालो अहोरात्रम्, अन्यथा प्रदेशद्वयदृष्ट सूर्योदय द्वयान्तरान्तरकालस्य भिन्नत्वात् अहोरात्र भेदः स्यात्। यावत् दिनेश दर्शनं तावत् दिनम्। अनेनैव प्रकारेण उक्तमपि वर्तते, दिनं दिनेशस्य यतोत्तरदर्शनं तमो तमीहन्तुरदर्शने सति। वस्तुतः एक प्रदेशस्थ द्रष्टुर् यावत् दिनेशं दर्शनयोग्यं कालविशेषः तावत् दिनम् इत्युक्तम्। यद्वा स स्वक्षितिजोपरि यावत् रविबिम्बसञ्चरणं तावती रात्रिः। यतो हि दिनरात्रि प्रमाण विषये भास्करेण प्रोक्तं वर्तते यत् दिनं दिनेशस्य यतोत्तरदर्शने तमो तमीहन्तिरदर्शने सति। अर्थात् क्षितिजोर्ध्वस्थे रवौ दिनं भवति, एवं च क्षितिजादधस्थे रवौ रात्रिर्भवति। एवमत्र दिनरात्र्योः प्रधानभूतकारणं दिनेशः अर्थात् सूर्यः एव परिलक्ष्यते। तथापि द्वितीयं प्रधानभूतं कारणं क्षितिजज्ञानमपि वर्तते। यादेशस्य स्थितिः अवबोध्यते, यतो हि क्षितिजवशात् विभिन्नेषु स्थानेषु भिन्न भिन्न दिनरात्रिप्रमाणानि च जायन्ते। अतोऽत्र प्रथमं भूमिस्थजनानाम् अहोरात्र व्यवस्था प्रतिपाद्यते। पश्यन्तु तावत् मानवानाम् अहोरात्र व्यवस्था इत्यस्य कीदृशी स्थितिः भवति। मानवानां संस्थितिः भूमौ कदम्बकुसुमग्रन्थि केसरप्रसरैरिव वचनाद् वचनवद् अस्ति। मानवानाम् अहोरात्र प्रमाणं 6 घटिकात्मिका भवति। यथोक्तं सौरसिद्धान्ते नाडीषष्ठ्यातु नाक्षत्रम् अहोरात्रं प्रकीर्तितम्। अर्थात् वस्तुतः प्रवाहवायुना प्रेरितं खेचरमिदं खगोलं सततं भ्रमणं करोति। तच्च भूमौ पृथक् पृथक् स्थानस्थितजनानां क्षितिजमपि पृथक् पृथक् भवति, येन क्षितिजान्तरवशात् रवेर्दर्शनमपि भिन्न भिन्न काले जायते।
अतोत्र दिनरात्रिमानमपि भिन्न भिन्न कालानुरोधेन भवति एव। यद्यपि निरक्षदेशेषु सर्वदा 30 घट्यात्मकं दिनं तत्प्रमाणा रात्रिश्च भवति, परन्तु साक्ष्यदेशेषु कुत्रचित् दिनमानम् अधिकं रात्रिमानम् अल्पम्। यदि रात्रिमानम् अधिकं तदा दिनमानम् अल्पं सिद्ध्यति। साक्ष्यदेशेषु चरोत्पत्तिवशात् अहोरात्र प्रमाणे न्यूनाधिकत्वं संभाव्ये, तथापि उभयोः मानं षष्ठिघटिकात्मकम् एवोपलभ्यते। प्रसंगेऽस्मिन् उक्तं भास्कराचार्येण स्वग्रन्थे सिद्धान्तशिरोमणौ। चरघटिरहिता सहिताक्रमात् तिथिमिता भवति खलु गोलयोः भवति तद्युदलं निजसावनं खगुड़तः पतितं रजनीदलम्। परंतु इयं विधि षट्षष्ट्यंशात्मक अक्षांश यावत् संभवति। इतरे स्थाने अक्षांशे वा भूगोलस्थितेः परिवर्तनवशात् भिन्नं भिन्नं दिनमानं जायते। यथोक्तमपि आचार्य भास्करेण षड्षष्टिभागाभ्यधिकाः फलांशाः यथात्र तत्रास्त्यपरो विशेषः लंबाधिकं क्रांतिरुदक च यावत् तावत् दिनं तत्र दिनप्रमाणम् इत्यनेन प्रकारेण भास्कराचार्येण सिद्धान्तशिरोमणौ प्रतिपादितं वर्तते। चेत् अस्य अर्थः क्रियते किं भवति? षट्षष्टिभागाभ्यधिका अर्थात षट्षष्ट्यंशात्मक अक्षांशाधिक्ये फलांशाः अर्थात फलरूपांशाः अक्षांशाः यस्मिन् स्थानस्य तत्रात्यपरो अर्थात तस्मिन् स्थाने वर्तते इतरे स्थाने विशेष अर्थात विशिष्टः। लंबाधिकम अर्थात लंबाधिकांश पर्यंतम क्रांतिरुदक अर्थात उत्तराक्रांति यावच्च तावत् दिनम अर्थात तावत् पर्यंतम दिवसम संततमेव अर्थात निरंतरम तत्र तस्मिन् स्थाने भवति। अस्य व्याख्या प्रसंगे यदा विचार्यते तदा किं भवति यत् यस्मिन् स्थानस्य अक्षांश फलांशा षट्षष्टितो अप्यधिकाः भवन्ति तत्र किमपि विशिष्टं भवति। तत्र लंबाधिकत्वे उत्तरक्रांतिपर्यन्तं निरन्तरं दिवसं भवति। एवमेव कुत्रचित् षष्टिघट्यात्मकं दिनं कुत्रचित् द्विमासात्मकं क्वचित् तु चतुर्मासात्मकं षड्मासात्मकं च दिनं दृश्यते। अस्मिन्नेव प्रसंगे पितॄणाम् अहोरात्र व्यवस्था विषये विचार्यते। आचार्य भास्करेण पितॄणां निवास प्रसंगे प्रोक्तं यत् पितॄणां निवासस्थानं विधोर्धभागे भवति। तत्र निवसन्तः पितरः यादृशं सूर्योदयम् अस्तादिकं च पश्यन्ति तादृगेव अहोरात्रं गण्यन्ते। यथोक्तमपि वर्तते यत् विधोर्धभागे पितरो वसन्तः स्वाधः सुधादिधितमामनन्ति पश्यन्ति तीर्थकं निजमस्तकोर्ध्वे दर्शे यतोस्माद्युदलं तदैस्याम् भारधान्तरत्तान्न विधोरधस्थं तस्मान्निशीथः खलु कौर्णमास्यां कृष्णे रविः पक्षदलेभ्युदेति शुक्ले स्तमेत्यर्थत एव सिद्धम्। अस्य श्लोकस्यापि चेत् शब्दानाम् अर्थः क्रियते तदा किं भवति स्वरूपं? विधोर्ध्वभागे अर्थात् चन्द्रस्योपरि भागे पितरो अर्थात् पितृगणाः वसन्तः निवसन्तः, स्वाधः अर्थात् स्वकीये अधः भागे सुधादीधितम् आमनन्ति अर्थात् चन्द्रस्य किरणाः आगच्छन्ति पश्यन्ति इत्यर्थः। ते अर्कम् अर्थात् ते सूर्यं निजमस्तकोर्ध्वे अर्थात् स्वकीये मस्तकस्य ऊर्ध्वभागे दर्शे अर्थात् अमावस्यायां यतो अस्मात् अर्थात येन प्रकारेण द्युदलम अर्थात दिवसे तदैसाम अर्थात तदा एतेषां भारधांतरत्वान् अर्थात नक्षत्रस्यार्धांतरेण न विधोः अधस्थम अर्थात चंद्रस्य अधभागस्थम तस्मान्निशीथा अर्थात तस्मात् रात्रिः खलु निश्चयेन पौर्णमास्याम अर्थात पूर्णिमायां तिथौ कृष्णे अर्थात कृष्णपक्षे रवि अर्थात सूर्य पक्षदलेभ्युदेति अर्थात कृष्णपक्षे उदयं प्राप्नोति। शुक्ले अस्तम एति इत्यर्थः शुक्लपक्षे अस्तम भवति अस्ते गच्छति इत्यर्थः। एव सिद्धम अर्थात इत्यनेन प्रकारेण अस्य सिद्धिर्भवति। वस्तुतः विधोर्ध्वभागे स्थिताः पितरः अमायां सूर्यं स्वमस्तकोपरि पश्यन्ति। भूगर्भाभिप्रायिकम् अमान्ते चंद्रपृष्ठस्थ पितरः सूर्यं स्वमस्तकोपरि पश्यन्ति। अतः अमान्तकाले चंद्रपृष्ठस्थे मध्याह्नकालः अर्थात दिनार्धकालो भवति। एवमेव पूर्णान्तकाले षट्रास्यान्तरे पितॄणां निशीथः अर्थात
रात्र्यर्धकालो भवति। एवं अत्र पितॄणां सूर्योदयः कृष्णपक्षसार्धसप्तम्याम् एवञ्च सूर्यास्तः शुक्लसार्धसप्तम्यां स्यादेव इति उक्त्वाधारेणापि सिद्ध्यति यत् केन प्रकारेण पितॄणाम् अहोरात्रव्यवस्था भवति। पश्यन्तु तावत् क्षेत्रेऽस्मिन् कीदृशम् अत्र अस्य स्वरूपं वर्तते। अत्र भू इत्युक्ते भुवः वर्तते, च इत्युक्ते चन्द्रः वर्तते, सु इत्युक्ते सूर्यः वर्तते, एवञ्च यत् खलु या खलु रेखा वर्तते सा तु सूर्योदय सूर्यास्तरेखा वर्तते वा क्षितिजः वर्तते। अनेनैवाधारेण मध्यमाधिकारे आचार्येण प्रोक्तं वर्तते। रवीन्द्रोर्युतिः संयुतिर्यावदन्या विधोर्मास एतच्च पैत्रं द्विरात्रम्। अतः अस्य कृते श्लोकोऽपि वर्तते। त्रिंशता तिथिभिर्मासश्चान्द्राः पितृमः स्मृतं निशा च मास पक्षान्तौ तयोर्मध्ये विभागतः। सूर्य सिद्धांत इत्थमुक्तं वर्तते। अस्य श्लोकस्य शब्दानां चेद् अर्थः क्रियते तदा किं भवति? त्रिंशता अर्थात् 63 संख्या परिमिता, तिथिभिर्मास चांद्र अर्थात् तिथि द्वारा संबंधितः मासः, पितृमः अर्थात् पैतृदिवसः, स्मृतम् अर्थात् विजानीयात्, निशा च अर्थात् तथा च रात्रवपि, मासपक्षान्तौ अर्थात् मासस्य अंतिम पक्षे, तयोर्मध्ये अर्थात् उभयोर्मध्ये, विभागतः अर्थात् विभागकरणत्वात्। अस्य व्याख्या प्रसंगे यदा विचार्यते तदा किं भवति? पितॄणाम् अहोरात्रं चान्द्रमासात्मकं भवति। 63 चान्द्रदिवसैः पितॄणाम् अहोरात्रं प्रजायते। तथा च एकपक्षीयः दिवसः एकपक्षस्य च रात्रिः भवति इति विभाजनेन ज्ञायते। अत्र देवासुराणाम् अहोरात्र व्यवस्था प्रसंगे विचार्यते। पूर्वं विचारणीयोऽयं विषयः यत् देवासुराणां निवासस्थानं कुत्र अस्ति तथा च तेषां क्षितिजं किम्? यतोहि एतन्निर्धारणं विना देवासुराणां रात्रिदिनप्रमाणं व्यवस्था न ज्ञायते। प्रसंगेऽस्मिन् सूर्यसिद्धान्ते प्राप्यते यत् भूगोलाध्याये उपरिष्टात् स्थितास्तस्य सेन्द्रा देवा महर्षयः अधस्तादसुरास्तद्वत् द्विषन्तोऽन्योन्यमाश्रिताः। अर्थात् उपरिष्टात् इत्युक्ते उपरि भागे, स्थितास्तस्य अर्थात् तस्य मेरोः संस्थिताः, देवाः अर्थात् समस्त देवतागणाः, महर्षयः अर्थात् देवर्षयः, अधस्ताद् असुराः तद्वत् तथैव तस्य अधोभागे असुराः संस्थिताः भवन्ति। द्विषन्योन्यमाश्रिताः अर्थात् ते परस्परं देवाः असुरेभ्यः असुराश्च देवेभ्यः द्वेषं कुर्वन्ति। अस्य चेत् सरलार्थः विचार्यते तदा किं भवति? अर्थात् मेरुगिरेः ऊर्ध्वभागे उत्तरस्यां ध्रुवदिशि इन्द्रसहिताः देवाः स्थिताः सन्ति। तथा च तस्य मेरो अधोभागे अर्थात् दक्षिणध्रुवदिशि यथा देवाः तथैव दैत्याः वर्तन्ते। देवाः असुरेभ्यः असुराश्च देवेभ्यः द्विषन्तः तिष्ठन्ति। भास्करेणापि प्रोक्तं वर्तते, वसन्ति मेरौ सुरसिद्धसंगा और्वे च सर्वे नरकाः स दैत्याः। अर्थात् यत् सौम्य ध्रुवधरातले सेन्द्राः देवाः निवसन्ति, यामे ध्रुवधरातले च दैत्याः निवसन्ति, तेषां मध्ये ध्रुवस्थानं विद्यते। अतः तेषां क्षितिजवृत्तं नाड़िवृत्तं भवति। यदा सूर्यः नाड़िवृत्तात् उत्तरदिशि सञ्चरति तदा देवानां दिनम्, एवञ्च यदा नाड़िवृत्तात् यामे दिशि सञ्चरति तदा दैत्यानां दिनं भवति। एवमेव यदा एकस्याः दिनं तदा अपरस्याः रात्रिः प्रजायते। अतोऽत्र मानवस्यैकसौरवर्षे देवासुराणाम् अहोरात्रं सिद्ध्यति। यतोहि नाड़ीवृत्तात् षड्राशि उत्तरदिशि सूर्यः सञ्चरति, एवञ्च षड्राशिः याम्यदिशि सञ्चरति एव। सूर्यसिद्धान्तस्य भूगोलाध्याये सर्वोत्तमम् अस्य वर्णनं प्राप्यते। किं वर्तते? पश्यन्तु तावत्। मेषादौ देवभागास्ते देवानां याति दर्शनम्, असुराणां तुलादौ तु सूर्यस्तद्भागसञ्चरः। देवासुरा विसुवति क्षितिजस्थं दिवाकरं, पश्यन्त्यन्योन्यमेतेषां वामसव्ये दिनक्षपे, अहोरात्र प्रमाणं च भानुर्भगणपूरणात्। तदनन्तरं चेत् श्लोकस्यास्य अर्थः क्रियते वा व्याख्या क्रियते तदा किं भवति स्वरूपं? पश्यन्तु तावत्। मेषादिप्रदेशे देवानां मेरुत्तराग्रवर्तीनां दर्शनं
षड्मासानन्तरं भवति। तुलादौ च निशाचराणां सञ्चरणकालः भवति एव। विश्वक्षेत्रे देवाः असुराश्च पृथिव्यां स्थितं दिवाकरं पश्यन्ति। सूर्यस्य भगणपूर्णे देवानाम् असुराणां च परस्परम् अहोरात्रं भवति। अर्थात् यदा देवानां दिवसः तदा दैत्यानां रात्रिः, यदा देवानां रात्रिस्तदा दैत्यानां दिवसोऽपि भवति। सूर्यः मेषादौ मेषादिप्रदेशे देवानां मेरोरुत्तराग्रवर्तीनां दर्शनं षड्मासानन्तरं प्रथमदर्शनं याति। विश्ववृत्तस्य तच्छितिजत्वात् एवं दैत्यानां मेरोर्दक्षिणाग्रवर्तीनाम् इति असुराणाम् इत्युक्तेन एव उक्तम्। तद्भागसञ्चरो दैत्यभागे समुद्रादि दक्षिणविभागस्थाः तुलादि मीनान्ता राशयो दक्षिणगोलस्तत्र सञ्चरो गमनं ज्ञाम्ये तादृशसूर्यतुलादिप्रदेशे तुकारात् अदर्शनानन्तरं प्रथमदर्शनं प्राप्नोति। तेषाम् अपि विश्ववृत्तक्षितिजत्वात् इति। अत्र सायनमेषादौ देवानां सूर्योदयदर्शनात् दिनारम्भः, मिथुनान्ते च मध्याह्नं, कन्यान्ते च सूर्यास्तो भवति एव। तुलादौ तु दैत्यानां दिनादिः, धनुरन्ते च तेषां मध्याह्नं, मीनान्ते च सूर्यास्तकालो भवति इति तु स्पष्टं वर्तते। तदनन्तरम् आगच्छति ब्रह्मणः अहोरात्रिव्यवस्था। अर्थात् अत्र पूर्वोक्तपरिभाषा बलेन अर्थात् दिनं दिनेशस्य यतोऽत्र दर्शने तमोतमी हन्तिरदर्शने सति इति परिभाषया यावद् रविदिनं तावद् दिनमिति उच्यते। तत्किं ब्रह्मणम् आकल्पं दिनमुक्तं सत्यं तदुच्यते यथोक्तमपि सूर्यसिद्धान्ते। इत्थं युगसहस्रेण भूतसंहारकारकः कल्पो ब्राह्मणः प्रोक्तं शर्वरी तस्य तावती। अस्य चेत् अर्थः क्रियते तदा किं भवति? इत्थम् अर्थात् अनेन प्रकारेण युगसहस्रेण अर्थात् युगसहस्रकस्य भूतसंहारकारकः अर्थात् प्राणिनां संहारकर्ता ब्रह्मणः, कल्पो अर्थात् कल्पसंज्ञकः कालमानं, ब्रह्ममः अर्थात् ब्रह्मणः दिनं, प्रोक्तम अर्थात् कथितं शर्वरी इत्युक्ते रात्रिः, तस्य ब्रह्मणः एव तावती अर्थात् एतावत् कालपर्यन्ताम् एव भवति इति तु स्पष्टं वर्तते। चेत् सरलार्थरूपेण दृश्यते तदा किं भवति यत् सहस्रसङ्ख्या महायुगैः सकलजीवानां प्रलयकृतः कल्पः भवति, तदेव ब्रह्मदिनं भवति, तावती प्रमाणा रजनी अपि भवति। एवमत्र प्रश्नः जायते यत् कथम् अत्र सम्भवते? तत्र अस्योपपत्तिः प्रसङ्गे आचार्य भास्करेण युक्तं यत् यदति दूरगतो द्रुहिणः चितेः सततमाप्रलयं रविमीक्षिते भवति तावदयं सहितश्च तद् युगसहस्रयुगं द्युनिसं विधेः। अर्थात् चेद् श्लोकस्य सरला शब्दार्थः क्रियते वा शब्दानाम् अर्थः क्रियते तदा किं भवति? यदति दूरगतो अर्थात् यतो हि दूरस्थः, द्रुहिणः अर्थात् ब्रह्मणः, क्षितेः अर्थात् पृथिव्याः, सततमाप्रलयम् अर्थात् प्रलयपर्यन्तं निरन्तरं रविमीक्षिते अर्थात् सूर्यं पश्यति, भवति अर्थात् संभवति, तावदयम् अर्थात् तावत् पर्यन्तं, सहितश्च अर्थात् शयनं करोति तथा तद् युगसहस्रयुगम् अर्थात् सहस्रयुगतुल्यं, द्युनिसम् अर्थात् दिनवरात्रिश्च विधेः अर्थात् ब्रह्मणः भवति। चेद श्लोकस्यास्य व्याख्या क्रियते वा सरलार्थः क्रियते तदा किं स्वरूपं समागच्छति? एवं पृथ्वीतः अति दूरवस्थितो ब्रह्मणः आप्रलयं सूर्यं पश्यति, एवं ब्रह्मणः सहस्रयुगात्मकं दिनम्, एवमेव दिनान्ते एतावती प्रमाणा रात्रिः अपि भवति। अस्योपपत्तिः अनेन प्रकारेण सारल्येन संभवति। वस्तुतः ब्रह्मणः दिनादौ सृष्टिः, दिनान्ते च लयः इति परिभाषया चेत् ब्रह्मणः दिनं भवति तदा सृष्ट्यारम्भः भवति, यदा दिनान्तः भवति तदा किं भवति? लयः भवति। दिनारम्भे एव सृष्टिनिर्माणः ब्रह्मणा क्रियते, एवञ्च दिनान्ते प्रलयेन सृष्टेः सृष्टिसमाप्तिः भवति इत्यर्थः। अत्र नवविधकालमानेषु अर्थात् ब्राह्मं दिव्यं तथापेत्यं प्राजापत्यं च गौरवं
सौरम च सावनम चांद्रम आर्क्षम मानानि वैनवा येषु मानेषु वस्तुतः एकमेव मानं वर्तते यत्र तस्मिन् माने किं भवति यत् दिनरात्र्योः भेदः न भवति, अर्थात अहोरात्र व्यवस्था न भवति। कस्मिन् माने प्रश्नमिदं तत्रोच्यते यत् प्राजापत्यमाने प्राजापत्यमानं किं वर्तते यत् मनवन्तरव्यवस्था च प्राजापत्यमुदाहृतम्, अर्थात प्राजापत्यमाने दिनरात्र्योः व्यवस्था न भवति। अनेनैव प्रकारेण सर्वेषु मानेषु तत्र दिनरात्रि व्यवस्था अपि वर्तते एव। अनेन प्रकारेण अहोरात्र व्यवस्था इत्यस्य सम्यक्तया वर्णनं वा व्याख्यानं मया कृतमस्ति अस्मिन् अध्याये। अतः अत्र आगच्छन्तु भवन्तः सर्वे। यत् पाठस्यास्य सारांशरूपेण चेत् अध्ययनस्य इच्छा वर्तते तदा किं भविष्यति पश्यन्तु तावत्। प्रदेशस्थद्रष्टुः सूर्योदय द्वयान्तराल कालो अहोरात्रम् इति तु, अन्यथा प्रदेशद्वयदृष्ट सूर्योदय द्वयान्तरान्तरकालस्य भिन्नत्वात् अहोरात्र भेदः स्यात्। यावत् दिनेश दर्शनं तावत् दिनं। वस्तुतः एकः प्रदेशस्थद्रष्टुर् यावत् दिने दर्शनयोग्यं कालविशेषं तावत् दिनम् इति उक्तम्। यद्वा स्वक्षितिजोपरि यावद् रविबिम्ब संचरणं तावती रात्रिः, यतोहि दिनरात्रि प्रमाण विषये भास्करेण प्रोक्तमपि वर्तते। अर्थात दिनं दिनेशस्य यतोत्र दर्शने तमो तमीहन्तुरदर्शने सति, अर्थात क्षितिजोर्ध्वस्थे रवौ दिनं भवति एवं च क्षितिजादधस्थे रवौ रात्रिः भवति। एवमत्र दिनरात्र्योः प्रधानभूतकारणं दिनेशः सूर्यः एव परिलक्ष्यते। यथोक्तमपि वर्तते वेदेषु मंत्रेष्वपि, अर्थात सूर्य आत्मा जगतस्तस्थुकश्च वा अंतश्चरति भूतेषु गुहायां विश्वतो मुखः त्वं यज्ञस्त्वं वषट्कारः आपो ज्योतिरसोमृतम्। तथापि द्वितीयं प्रधानभूतकारणं क्षितिजज्ञानमपि वर्तते, यया देशस्य स्थितिः अवबोध्यते। यतोहि क्षितिजवशात् विभिन्नेषु स्थानेषु भिन्न भिन्न दिनमान प्रमाणानि रात्रि प्रमाणानि च जायन्ते। वस्तुतः तत्र कारणं वर्तते किं? तत्र क्षितिजस्य निर्माणं खमध्याद् भवति। तत्र निरक्षप्रदेशखमध्यात् निरक्षक्षितिजवृत्तस्य निर्माणं भवति। तत्तु उन्मण्डलनाम्ना इति व्यवह्रियते, अर्थात उन्मण्डलवृत्तमपि कथ्यते। एवञ्च भिन्न भिन्न स्थानां जनानां खमध्यात् विभिन्न क्षितिजादिकानां निर्माणं भवति। तत्र तस्माद् एव निर्माणात् किं भवति यत् कुत्रचित् स्थानेषु लङ्काक्षितिजात् स्वक्षितिजम् अधस्थं भवति, एवं च कुत्रचित् किं भवति यत् लङ्काक्षितिजात् स्वक्षितिजम् उपरि तिष्ठति। अतः सूर्यस्तु भिन्न भिन्न काले भिन्न भिन्न स्थाने भिन्न भिन्न क्षितिजेषु गच्छति इत्यर्थः। तदनन्तरं तु मानवानां स्थितिः भूमौ कदम्ब कुसुमग्रन्थि केसरप्रसरैरिव अस्ति। मानवानाम् अहोरात्रि प्रमाणं षष्ठिघट्यात्मिका भवति। यथोक्तं सौरसिद्धान्ते नाडिषष्ट्या तु नाक्षत्रम् अहोरात्रं प्रकीर्तितम्। वस्तुतः प्रवाहवायुना प्रेरितं सखेचरमिदं भगोलं सततं भ्रमणं करोति। तच्च भूमौ पृथक् पृथक् स्थानस्थितजनानां क्षितिजमपि पृथक् पृथक् भवति। येन क्षितिजान्तरवशात् रवेर्दर्शनमपि भिन्न भिन्न काले जायते। अत्र ध्यानं दातव्यं यत् अहोरात्र व्यवस्था दानवानां, देवानां, पितॄणां, ब्रह्मणः कृते च पृथक् पृथक् वर्तते। तेषां स्वस्वमानेन अहोरात्रं भवति। इत्यनेन प्रकारेण पाठेऽस्मिन् अहोरात्र व्यवस्था इत्यस्य सम्यक्तया मया वर्णनं क्रियते वा कृतं वर्तते। अतः पाठस्यास्य परिपूर्तिः अत्रैव भवति इत्युक्त्वा प्रणमामि, विरमामि। जयतु संस्कृतं, जयतु भारतम्।